श्रीमद्भागवतम् एतावद् स्कन्धम् एतावद् अध्यायम् अथ अष्टमोऽध्यायक श्रीशुकवाच पीते घरे वृषाङ्केन प्रीतास्ते अमरधानवाः मम तुस्तरसा सिन्धुं तथो तथोभवत् तामाग्निहोत्रिमृषयो जगृहर्ब्रह्मवादिनः यज्ञस्य देवयानस्य मेध्यायः विषे नृप तत उच्चैश्रवाणामहयो अभुक्षन्द्रपाण्डुरग तस्मिन् बलिस्पृहां चक्रे नेन्द्र ईश्वरशिक्षया तत ऐरावतो नाम वारनेन्द्रो विनिर्गतः दन्दैश चतुर्विश्वेताद्रेर्हरन् भगवतो महीं कौस्तुभाग्यमभूत्रत्नं पद्मरागो महोदधेहे तस्मिन् हरिस्पृहां चक्रे वक्षोऽलङ्करेण मनौ ततो अभवत् पारिजात सुरलोकविभूषणं पूरयत्यर्तिनो योर्तै शश्वद्भुवि यथा भवान् ततश्च अप्सरसो जाता, जाता निष्कण्ठ्यसुवाससः रमण्यस्वर्गिणां वल्गु गतिलीलावलोकनैः ततश्च विरभूत् साक्षात् श्रीरमा भगवत्परा रज्जयन्ति दिशकान्त्या विद्युत्सौधामनीयता तस्यां चक्रुस्पृकां सर्वे सुसरासुरमानवाः रूपोद्धार्यवयोवर्णमहिमा क्षिप्तचेतसः तस्यासनम् आनीन्ये महेन्द्रो मगदद्भुतं मूर्तिमत्यशरीश्रेष्ठो हेमकुम्भे जलं शुचि अभिशेषनिखभूमिर् आहरत् सकलौषधिः गावपञ्च वसन्तो मधुमाधवौ ऋषय कल्पयान् चक्रुः अभिषेकं यथाविधि जगुर्भ्राणि गन्धर्वा नत्यश नन् ऋतुर्जगुः मेघामृतङ्गपनवम् उरजानक व्यनादयञ्चङ्कवेणोवीनस्तु मुलनिस्वनान् ततोऽभिशिषिशुदेवीं श्रियं पद्मकरां सतीं समुद्रपीत कौशेय समुद्रपितकौशेयवाससि समुपाहरत् वरुणस्रजं वैजयन्तीं मधुना मत्तषट्पदाम् भूषणानि विचित्राणि विश्वकर्मा प्रजापतिः हारं सरस्वति पद्मभजो नाकाशकुण्डले तत्कृतस्वस्त्ययनोत्पलस्रजं दधद्वीरे पां परिगृह्य पाणिना चशालवक्त्रं सुखपोलकुण्डलं सव्रीडहासं ददधि सुशोभनम् स्तनद्वयं साति समं, निरन्तरं चन्दनकुङ्कुमोक्षितं ततस्ततो नूपुरवल्गुषिचितेर्विसर्पति हे सा विलोकयन्ति निरवध्यमात्मनः पदं ध्रुवं शाव्यभिचारिसद्गुणं गन्धर्वयक्षासुरसिद्धचारेणत्रैविष्टपेयादिशुनान्वविन्दत नूनं तपो यस्य न मन्युनिर्जयो ज्ञानं क्वचित्तजनसङ्गवर्जितम् कश्चिन्माकांस्तस्य न कामनिर्जयः स ईश्वर किं परतोश्रयः धर्मक्वचित्तत्र न भूतसंहृतं त्याग क्वचित्तत्र न मुक्तिकारणं वीर्यं न पुंसोऽस्त्यज वेगनिष्कृतं न हि द्वितीयो गुणसङ्गवर्जितः क्वचित् चिरायुर्नखि शीलमङ्गलं क्वचित्ततप्स्यस्ति न वेद्यमायुषग यत्रोभयं कुत्र च सोप्यमङ्गलक सुमङ्गलकर्शनकाङ्क्षते हि मां एवं विमृष्याव्यभिचारि सद्गुणैः वरं निजैकाश्रय तया गुणाश्रयम् ं रेवरं सर्वगुणैरपेक्षितं रमा मुकुन्तं निरपेक्षमीप्सितं तस्यां सदेशंशतिं नवकञ्चमालां माध्यन्मतुव्रतवरुतगिरोपगुष्टां तस्तो निधाय निकटे चतुरस्वधाम स्वरीरहासविकसन्नयनेन याताः तस्याश्रयश्रीजगतो जनको जनन्या वक्षो परमं विभूतेः श्री स्वाप्रजासकरुणेन निरीक्षणेन यत्र स्थितैर्दयतःधिपतिं श्रीलोकान् शङ्कतुर्यमृतङ्गानां वादित्राणां पृथुस्वनग देवानुगानां सस्त्रीणाम् नृत्यतां गायतामभूत् ब्रग्मरुद्रा मुख्या सर्वे विश्वश्रुजो विभुं ईडिरेवितै मन्त्रैस्तल्लिङ्गैः पुष्पमर्षिणः श्रिया विलोकिता देवा स प्रजापतय प्रजाः शीलादिगुणसम्पन्नालेभिरे निर्वृतिं पराम् निसत्वा लोलुपा राजन्निरुत्योघाघतत्रपाका यदाक्षोपेक्षिता लक्ष्म्या बभुवर्धैत्यधानवाका अतासीत् वारुणी देवी कन्याकमलोचना गृहुस्तां जगृहस्ताम्बै हरेरनुमतेन ते अथो दतेर्मध्यमानात् काशपैरमृथार्तिभिः उदतिष्ठन्महाराजपुरुष परमाद्भुतः दीर्घपि वरदोर्दण्डकम्बुग्रीवोऽनक श्यामलस्तरुणश्रद्वि सार्वाभरणभूषितः पीतवासा महोरस्क सुमृष्टमणिकुण्डलक स्निग्धकुञ्चितकेशान्त सुभगत्सिंहविक्रमः अमृतापूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षाद्विष्णो रंशां सम्भवः धन्वन्तरिरिति ख्यात आयुर्वेदतृगिजवाकतमालोक्यासुरा सर्वे कलशं सामृततावृतम् लिप्सन्त सर्ववस्तूनि से कलशं तरसाहरन् नीयमाने असुरैस्तस्मिन् कलशे अमृतभाजने विषन्नमनसो देवा हरिं शरणमाययुः इति धैन्यमालोक्य भगवान् भृत्य कामकृत् मा क्यतमितों वा साधयिष्ये मितकलिरभूतेषां तदर्थे दर्शचेतसाम् अहं पूर्वमहं पूर्वं, पूर्वं न त्वं न त्वमिति प्रभो देवास्वं भागमर्हन्ति ये सत्रयाग सत्र याग इवैतस्मिन्नेष धर्मसनातनः इति स्वान् प्रत्यषे धन्वैदैतेया जातमत्सराः दुर्बला प्रबलान् राजन् गृहीतकलशान्मुकुः एतेस्मिन्नन्तरे विष्णो सार्वोपायविधीश्वरः दधार दधारपरमाद्भुतम् प्रेक्षणीयोत्पलश्यामं सर्वावयवसुन्दरं समानकर्णाभरणं सुख ओलोनसाननं नवयवननिवृत्तस्तनभारकृसोदरं मुखमोद अनुरक्तालिजङ्कारोद्विघ्नलोचनं बिभ्रत् स्वकेशभारेण मालामुत्पुल्लमल्लिकाम् सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितं विरजाम्बरसंवित निथं बद्वीपशोभया काञ्चाप्रविलसत्वल्कुशल चरणनूपुरं स व्रीदस्मितविक्षिप्त भ्रूविलासावलोकनैः दैत्ययोत्पचेतस्काममुद्धिपयन्मुहुः एते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे भगवन्मायोपलम्बनं नाम अष्टमोऽध्याय नमः श्रीहर्ये नमः गोपिकाजीवनस्मरणं नम, गोविन्दा गोविन्द सद्गुरुनाथमकराजिके जय